भारतम् अस्माकं देशः। वयं सर्वे भारतीयाः परस्परं भ्रातरः भगिन्यश्च। अस्माकं देशः प्राणेभ्योऽपि प्रियतरः अस्ति। अस्य समृद्धौ विविध संस्कृतौ च वयं गौरवम् अनुभवामः। वयम् अस्य सुयोग्याः अधिकारिणः भवितुं सदा प्रयत्नं करिष्यामः। वयं स्वमातापितरौ शिक्षकानां गुरुजनानां च सम्मानं करिष्यामः। सर्वे च शिष्टतया व्यवहारं करिष्यामः। वयं स्वदेशं देशवासिनश्च प्रति विश्वासभाजः भवेम। तेषां कल्याणे समृद्धौ च अस्माकं सुखं निहितम् अस्ति। जयतु भारतम्।